योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासक्षेत्रस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारम् आषाढमासे कृष्णपक्षे द्वादश्यां भौमवासरे एतदनुसारं जुलै मासस्य 22तमे दिनाङ्के 25 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति रसराजप्रभोः महती कृपा। तर्हि विभोर्वात्सल्येन पुनरेकवारमद्य अस्माभिः मङ्गलाचरणपूर्वकम् एतस्य मङ्गलग्रन्थस्य काचित् यात्रा विधीयते। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः स्वाध्यासापनयं कुरु इति सन्दर्भे यत् प्रेरयन्ति तत्र अस्माभिः ज्ञातं प्रतीतिर्जीवजगतोः स्वप्नवद्भाति यावता तावन्निरन्तरं विद्वन् स्वाध्यासापनयं कुरु। मिथ्याज्ञाननिवारणाय या जागृतिः अपेक्षिता वर्तते कियत्कालपर्यन्तं सा जागृतिः अस्माभिः रक्षणीया। तर्हि अस्माभिः ज्ञातं यत् समाजे जगति द्विविधौ महापुरुषौ भवतः। एकः भवति कारकपुरुषः, द्वितीयः भवति मुक्तपुरुषः। उभयत्र स्थितिः समाना वर्तते, किन्तु यः मुक्तपुरुषः अस्ति तथापि सः अन्यस्य जीवनमुक्त्यै अपि यत्नशीलः भवति इति प्रथमः प्रकारः वर्तते महापुरुषस्य। द्वितीयः प्रकारः अस्ति यः जीवन्मुक्तः अस्ति सः वास्तविकरूपेण संसारादपि मुक्तः वर्तते। बाह्यजगता सह तस्य सम्पर्कः एव नास्ति, सम्बन्धः एव नास्ति। यथा अष्टावक्रमुनिः जीवन्मुक्तपुरुषः वर्तते,
तद्वत् जनकः अपि मुक्तपुरुषः अस्ति। मिथिलायां प्रदग्धायां न मे दहति किंचन एतादृशः भावः जनके आसीत् इति कृत्वा अष्टावक्रेण उपदेशः तत्र प्रदत्तः वर्तते। अत्र एका श्रीमद्भगवद्गीता अस्ति, द्वितीया अष्टावक्रगीता वर्तते। भगवद्गीतायां भगवान् पुरुषार्थं करोति यद् अर्जुनः युद्धं कुर्यात्, अर्जुनेन युद्धं कर्तव्यम्, अर्जुनः उपदिष्टः। एवं प्रकारेण परमात्मना स्वज्ञानोपदेशः प्रदत्तः। एवं च तेनाधारेण अर्जुनस्य या मतिः आसीत् सा परिवर्तिता। अर्थात न योत्स्ये इति गोविंद न योत्स्ये। गीतायाः प्रारम्भः वास्तविकरूपेण कुतः भवति वा गीतायाः या एका स्थितिः वर्तते सा कियती वर्तते। तर्हि उक्तमस्ति अर्जुनः वदति न योत्स्ये, एतादृशी मानसिकता आसीत् अर्जुनस्य। परमात्मना ज्ञानोपदेशः प्रदत्तः। तेनाधारेण अर्जुने परिवर्तनम् आगतं। कियदागतं, किम् आगतं? तर्हि करिष्ये इति अर्जुनेन अन्ते उक्तं। न योत्स्ये इत्यस्य प्रारम्भः, करिष्ये इत्यत्र परिसमाप्तिः। तर्हि वास्तविकरूपेण एतावती भगवद्गीता अस्ति। अर्जुनः कथयति अहं युद्धं न करिष्ये। एवं च अन्ते स एव अर्जुनः कथयति करिष्ये वचनं तव। तर्हि यः युद्धाद् विमुखः अर्जुनः स एव भगवतः ज्ञानोपदेशेन युद्धं कर्तुं प्रवृत्तः सञ्जातः। न केवलं युद्धं कर्तुम्, अपि तु परमात्मनः यद् वचनमस्ति तद् वचनपरिपालनाय सन्नद्धः सञ्जातः अर्जुनः। तर्हि भगवता तु परिश्रमः कृतः। यद् अर्जुनः नेच्छति स्म युद्धं कर्तुं तस्य प्रवृत्तिः मानसिकता च नासीत्, किन्तु सा परिवर्तिता। अष्टावक्रगीता अपि उत्तमा एका गीता अस्ति। तत्र अष्टावक्रः प्रयत्नं न करोति। आदौ एव जनकः सिद्धः अस्ति वचनपालनाय, सः प्रतिबद्धः अस्ति, समर्पितः अस्ति। भगवद्गीतायां तु भगवान् वारद्वयं वारत्रयं कथयति यत् मन्मना भव मद्भक्तो मद्याजिमां नमस्कुरु, मय्येव मनः आधत्स्व मयि बुद्धिं निवेशय। एवं प्रकारेण भगवान् वारं वारं कथयति यत् तव मनः यदियं तव बुद्धिः मयि नास्ति, आदौ त्वया तत् कर्तव्यं वर्तते। तदर्थं सः कथयति, भगवान् कथयति, अर्जुनः कथयति अहं करिष्ये। एकवारं तु तेन उक्तमपि यत् मोहोऽयं विगतो मम। 11 अध्याये अर्जुनेन उक्तम् अयं मम मोहः विगतः। तथापि पुनः कदाचित् मोहः समुत्पन्नः इति कृत्वा पुनः 18 अध्याये स एव अर्जुनः पुनः वदति नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादान् मयाच्युतः, स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। तर्हि अत्र अर्जुनस्य स्थितिः विपरीता वर्तते। अर्थात् कदाचित् प्रवृत्तः कदाचित् निवृत्तः। सः स्वयं निर्णयं कर्तुं न शक्नोति मया किं कर्तव्यं। सः अर्जुनः भगवतः अग्रे वदति यदि अहं युद्धं करिष्यामि चेत् अहं पापभाक् भविष्यामि। यस्य सन्मुखे भगवान् भवति, यस्य सन्मुखे भगवान् उपस्थाय कथयति यद् युद्धं कुरु युध्यस्व, तथापि सः पापस्य पुण्यस्य विचारं करोति। कीदृशः अयम् अर्जुनः? तर्हि इयम् एका स्थितिः वर्तते अर्जुनस्य गीताश्रवणाय। विषादयोगात् सः प्रसादयोगं प्रति गच्छति। अर्थात् पूर्वभूमिका अर्जुनस्य तादृशी नासीत् यत् साक्षात् ज्ञानोपदेशः दातुं तत्र अवसरः स्यात्। किन्तु अष्टावक्रेण या गीता श्राविता तदर्थं तु जनकः सिद्धः अस्ति।
सत्पात्रभूतः वर्तते। गुरुं प्रति तस्य पूर्ण श्रद्धा अस्ति, समर्पणम् अस्ति। मनः न पीडयति, बुद्धिः न कुण्ठयति, कुण्ठिता बुद्धिः नास्ति, चञ्चलं मनः नास्ति। अर्थात् चित्तवृत्तिः सिद्धा वर्तते जनकस्य। पश्चात् तत्र अष्टावक्रः गीतां वा ज्ञानोपदेशं ददाति। तर्हि महापुरुषाणाम् इदमपि एकं वचनं वर्तते यत् भगवद्गीतायां तु भगवता पुरुषार्थः कृतः, पश्चात् स्वकार्यं साधितम्। अर्थात् परमार्थस्य विश्वकल्याणस्य यद् आवश्यकं कार्यम् अर्जुनेन कारणीयमासीत् तत् कारितम्। किन्तु अष्टावक्रगीतायाम् अष्टावक्रः साक्षात् शुद्ध ज्ञानोपदेशं ददाति। अतः कदाचित् कुत्रचित् तुलनायां भगवद्गीतायाः अधिकम् अष्टावक्रगीतायाः महत्त्वं वर्तते। भवतु अत्र भगवद्वाणी अस्ति, तत्र कस्यचित् महापुरुषस्य अष्टावक्रस्य वाणी वर्तते, किन्तु यदि मूलग्रन्थरूपेण अष्टावक्रगीता यदि प्राप्यते चेत् सा आद्योपान्ततया एकवारं पठनीया। संस्कृतभाषायाम् उपदेशः अष्टावक्रेण यः प्रदत्तः, यथा भगवद्गीतायां 700 श्लोकाः सन्ति, तद्वद् अष्टावक्रगीतायाः मूलग्रन्थः यदि लभ्यते चेत् एकवारं तस्य आद्योपान्ततया पारायणं कृत्वा तस्य अभ्यासः कर्तव्यः। तादृशः महत्त्वपूर्णः ग्रन्थः वर्तते। तर्हि अत्र श्रीकृष्णस्य उदाहरणमपि तादृशं वर्तते, अष्टावक्रस्यापि उदाहरणं तादृशं वर्तते यद् इमौ द्वावपि जीवन्मुक्तौ। भगवतः तु जीवन्मुक्तता विषये वा जीवन्मुक्त्यै अधिकं किमपि वक्तुम् अवसरः नास्ति। कारणं स एव सर्वान् जीवन्मुक्तावस्थायां प्रापयति। किन्तु अष्टावक्रः अपि तादृशः समर्थः महापुरुषः वर्तते यः जीवन्मुक्तः, तथापि जनकस्य कल्याणाय ज्ञानोपदेशं दातुं सः पुनः राज्यम् आगत्य उपदिशति, उपदिष्टवान्, ज्ञानमदात्। तर्हि एवं प्रकारेण अत्र एकः महापुरुषः, एकः जीवन्मुक्तः पुरुषः तादृशः भवति यः संसारे स्थित्वापि जीवन्मुक्तः अस्ति, एवं च अन्येषां कल्याणाय तेषां प्रवृत्तिः भवति। द्वितीयः प्रकारः वर्तते स्वयं जीवन्मुक्तः अस्ति इति कृत्वा संसारमुक्तः, जीवन्मुक्तः, समाजमुक्तः, राष्ट्रमुक्तः, विश्वमुक्तः, जगता सह सम्बन्धः एव नास्ति, कुत्र अस्ति, किं करोति, का दिनचर्या, का जीवनशैली, किं खादति, कदा स्वपिति, न कोऽपि जानाति, कुत्रचित् एकान्ते सः निवसति। तर्हि इदमपि एकं लक्षणं वर्तते जीवन्मुक्तपुरुषस्य। एवं च संसारे स्थित्वापि केचन जलकमलवत् पद्मपत्रमिवाम्भसा एवं प्रकारेण ते स्थातुं शक्नुवन्ति। तर्हि अत्र एवं प्रकारेण उदाहरणं प्रदत्तं वर्तते भगवत्पादेन। एवं च उक्तमस्ति यत् प्रतीतिर्जीवजगतो स्वप्नवद् भाति यावता तावन्निरन्तरं विद्वन् स्वाध्यासापनयं कुरु। मया स्व आत्मकल्याणं तु कृतं वा मार्गः लब्धः, तद्वदन्यस्य किम्, अन्येषां किम्। कश्चिद् महापुरुषः जीवन्मुक्तः भवति, एवं च केचन महापुरुषाः तादृशाः भवन्ति ये स्वयं तु जीवन्मुक्ताः सन्ति, किन्तु अन्यान् वा अन्येभ्यः अपि ते मुक्तिं प्रयच्छन्ति, मार्गं प्रशस्तं कुर्वन्ति। स्वात्मकल्याणं कृत्वा एव ते इतः यान्ति एतादृशं न भवति। अन्येषामपि कल्याणविषये, आत्मकल्याणविषये, जीवन्मुक्त्यै ते विचारशीलाः भवन्ति। तर्हि तावत्कालपर्यन्तं स्वाध्यासापनयं कुरु। तर्हि अत्र जीवस्य प्रतीतिः, जगतः प्रतीतिः यावत्कालपर्यन्तं भवति तावत्कालपर्यन्तं तु ज्ञानस्य उदयः नास्ति वा मिथ्याज्ञानस्य निवारणं नास्ति। किन्तु तदपि यदा स्वप्नवत् प्रतीयते, स्वप्नावस्थायां तु स्वप्नः स्वप्नः भवति, किन्तु जागृतावस्थायामपि यत्किमपि भवति तत्सर्वमपि स्वप्नः, स सर्वः अपि स्वप्नः।
एवं प्रकारेण यदा दृढः विश्वासः भवति, दृढं ज्ञानं भवति, तदानीं मिथ्याज्ञानस्य निवृत्तिः भवति इति अत्र भगवत्पादैः प्रोक्तं वर्तते। अत्र मुक्तपुरुषाणां जीवनशैली, स्वभावः, प्रभावः, दिनचर्या, जीवनयात्रा एतत् सर्वं कीदृशं भवति तदग्रिमे श्लोके भगवत्पादाः प्रतिपादयन्ति। निद्राया लोकवार्तायाः शब्दादेरपि विस्मृतेः क्वचिन्नावसरं दत्त्वा चिन्तयात्मानमात्मनि। निद्रायाः लोकवार्तायाः शब्दादेः अपि विस्मृतेः क्वचित् न अवसरं दत्त्वा चिन्तय आत्मानम् आत्मनि इति पदच्छेदः। अयमपि एकः महत्वपूर्णः श्लोकः। भगवत्पादानां तु वाणी एव महत्वपूर्णा वर्तते, किन्तु अत्र किं कथयति, तर्हि यदा स्वाध्यासापनयं कुरु एवं प्रकारेण भगवत्पादैः यावन्तः श्लोकाः प्रतिपादिताः, तदन्ते ते कथयन्ति मिथ्याज्ञानस्य निवृत्तिः तदनन्तरं किं। यथा गुरुवष्टकमस्ति तत्र वर्तते ततः किं ततः किं ततः किं ततः किं। चतुर्वारम् उक्तमस्ति, किन्तु चतुर्णामपि अर्थः भिन्नः वर्तते। तद्वदत्र भगवत्पादाः पुनः कथयन्ति, साररूपेण इदमेव वर्तते यद् आत्मना आत्मनि चिन्तनं कुरु। तर्हि वस्तुतः बुद्ध्या मनसः निग्रहं कृत्वा आत्मचिन्तनं कर्तव्यम्, अयं सारः अस्ति इति कृत्वा भगवद्गीतायां सोपानानि प्रदर्शितानि सन्ति, भगवता उक्तानि सन्ति। इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः, मनसस्तु परा बुद्धिः, यो बुद्धे परतस्तु सः। सा यात्रा प्रदत्ता। मनसः स्वभावः कीदृशः वर्तते तदर्जुनेनापि प्रतिपादितं, भगवता अपि उक्तं, सत्यमस्ति। मनः चञ्चलमस्ति, किन्तु मम विभूतिः अस्ति इति कृत्वा भगवता उक्तम्, इन्द्रियाणां मनश्चास्मि। तर्हि मनः अपि सामान्यं नास्ति, अस्माभिः तेन प्रकारेण तेन भावेन स्वीकर्तव्यं वर्तते यत् परमात्मना विभूतिरस्ति। किन्तु यदि बुद्धिः मनसि निग्रहं कृत्वा वा मनसा निग्रहं कृत्वा सा बुद्धिः स्थिरा भवति चेत् अग्रे गत्वा आत्मचिन्तनस्य प्रारम्भो भवति, सा दशा आगच्छति, अवस्था आगच्छति इति अत्र कथनस्य तात्पर्यम्। तर्हि अत्र उक्तं, यदि मनुष्यः जीवन्मुक्तः भवति तदर्थं तेन किं किं कर्तव्यं भवति। जीवन्मुक्तः पुरुषः कीदृशः भवति, यथा भगवद्गीतायाम् उक्तं यत् स्थितप्रज्ञः पुरुषः कीदृशः भवति, स्थितप्रज्ञस्य लक्षणानि कानि भवन्ति। तर्हि अर्जुनेन यथा पृष्टं, कया रीत्या सः उपविशति, कया रीत्या सः चलति, कया रीत्या सः वदति। तर्हि त्रिधा स्थितप्रज्ञपुरुषस्य लक्षणानि ज्ञातुं शक्यते। तद्वदत्र भगवत्पादाः कथयन्ति, यः जीवन्मुक्तः अस्ति, यः आत्मकल्याणाय प्रवृत्तः भवति, सः एतद् न करोति वा एदम् इत्थं करोति। तर्हि सर्वप्रथमम् उक्तं निद्रायाः त्यागः। महापुरुषाणां निद्रा बहु स्वल्पा भवति। या निशा सर्वभूतानां प्रसिद्धं वाक्यं भगवद्गीतायामेव भगवता उक्तं वर्तते। भगवद्गीतायाम् अर्जुनस्य एकं सम्बोधनमस्ति, गुडाकेशः। गुडा अर्थात् निद्रा। तर्हि निद्रायां यस्य विजयः वर्तते, अर्थात् यः गुडाकेशः भवति तदग्रे ऋषिकेशः आगच्छति, तयोर्द्वयोर् सम्बन्धः भवति। अतः ये जागृतपुरुषाः भवन्ति ते सदा सर्वदा जागृताः भवन्ति इति न, किन्तु तेषां निद्रा अपि स्वल्पा भवति। एवं च कदाचित् ते निद्रायां भवन्ति चेदपि ते जागरूकाः एव भवन्ति। यथा भगवान् बुद्धः, यस्य शिष्यः आनन्दः सदा सर्वदा पश्यति, मम गुरुः एकस्याम् अवस्थायां स्वपिति, यस्याम् अवस्थायां स्वपिति तस्यामेव अवस्थायां
अयं प्रबुद्धपुरुषः पुनः जागृतः भवति, पादसञ्चालनं न भवति, हस्तसञ्चालनं न भवति, वामकुक्षि दक्षिणकुक्षि एवं प्रकारेण शरीरपरिवर्तनं न भवति, एकस्यामेव स्थितौ मम गुरुः स्वपिति। पुनश्च बुद्धस्य स्वभावः आसीत् यदा वामकुक्ष्या सुप्तः बुद्धः यदा दक्षिणकुक्षिं कर्तुं प्रभवति तस्मिन् समये पुनः सः जागृतः भवति, पुनः न स्वपिति। एवमेव शय्यायाम् आलोडनं न करोति, अर्थात् सर्वासु अवस्थासु ते जागृताः भवन्ति। अस्माभिः विचार्यते ते सुप्ताः सन्ति, किन्तु शयनेपि तेषां चिन्तनं चलति। ते सुप्ताः सन्ति इति ते जानन्ति यदहं सुप्तः अस्मि। अस्माभिस्तु यदा शयनं क्रियते तदानीं विस्मर्यते यदहम् अहम् अस्मि, वयं सर्वं विस्मरामः, कारणं निद्रा बहु प्रगाढरूपेण अस्मासु राज्यं करोति, तस्य अधिकारं दर्शयति। तर्हि अत्र भगवत्पादैः उक्तं निद्रायाः त्यागः इदमेकं प्रोक्तम्, अर्थात् अल्पीयसि निद्रा, अधिकः कालः निद्रायां न गच्छति। सामान्य सुभाषिते अपि तत्र सुभाषितकारेण उक्तं वर्तते, काव्यशास्त्रविनोदेन कालो गच्छति धीमता, व्यसनेन तु मूर्खाणां निद्रया कलहेन वा। यः अधिकां निद्रां करोति सः अपि मूर्खः शास्त्रदृष्ट्या। भवतु गुर्जरभाषायां तु उक्तमस्ति सूता जेवुं सुख नहीं, किन्तु यदि शयनं नास्ति, निद्रावस्था नास्ति, किन्तु तन्द्रावस्थायाम् एव केवलं मनुष्यः शय्यायां पतितः भवति, एवं च कालयापनं करोति चेत् सः मूर्खः अस्ति इति सुभाषितकारेण उक्तं वर्तते। निद्रायां कलहे येषां कालः गच्छति, व्यसने ते सर्वेपि मूर्खाः सन्ति। काव्यशास्त्रस्य चर्चायां महापुरुषाणां कालः गच्छति, यथा उक्तं प्रातर्द्यूतप्रसंगेन, मध्याह्नस्त्रीप्रसंगतः रात्रौ चौर्यप्रसंगेन कालो गच्छति धीमतां। प्रातःकाले महाभारतस्य अध्ययनं, मध्याह्नकाले रामायणस्य अध्ययनं, रात्रौ च पुनः श्रीमद्भागवत महापुराणस्य अध्ययनम्, एवं प्रकारेण ये कालयापनं कुर्वन्ति ते महापुरुषाः भवन्ति। एवं च धीमतां कालः एवं प्रकारेण गच्छति। तर्हि अत्र एकं तु दूषणं प्रदत्तं निद्रा। मनुष्यस्य अर्धं जीवनं निद्रायां गच्छति। यदि गणना क्रियते चेत्, कालस्य मूल्याङ्कनं क्रियते चेत् ज्ञातुं शक्यते, कारणं यावन्तः दिवसाः सन्ति तावत्यः रात्रयः सन्ति। तर्हि अर्धं जीवनं तु निद्रायामेव गतम्। आयुर्नश्यति पश्यतां प्रतिदिनं रात्रौ तदर्धं गतम्, एतदपि उक्तं वर्तते। तर्हि अत्र आयुर्वर्षशतं नृणां परिमितं रात्रौ तदर्धं गतम्, एवमपि सुभाषितकारेण उक्तं वर्तते। तर्हि अत्र सर्वप्रथमं दूषणं प्रदत्तं निद्रायाः। द्वितीयं दूषणं दत्तमस्ति लोकवार्तायाः, लौकिकजगतः चर्चा। कः किं करोति, कः कुत्र गच्छति, केन सह किं करोति, एवं प्रकारेण किं खादति, किं धरति, कुत्र अटति, कियान् धनव्ययः, एवं च बाह्यजगतः एव चर्चा। श्रीमद्भागवत महापुराणे महात्म्ये उक्तमस्ति, अन्यस्य दोषगुणचिन्तनमाशु मुक्त्वा सेवा कथा रसमहो नितरां पिबत्वम्। अन्यः किं करोति तत्सर्वं त्यज। न केवलम् अन्यस्य दोषविषये चर्चा करणे एव दोषः वर्तते, गुणानां चर्चा अपि न कर्तव्या। कारणम् अद्य कदाचित् अस्माभिः गुणानां चर्चा क्रियते, तस्य तु द्वन्द्वसम्बन्धः वर्तते इति कृत्वा अद्य गुणस्य चर्चा क्रियते, स्वदोषस्य चर्चा भविष्यति इति कृत्वा अन्यस्य दोषगुणचिन्तनमाशु मुक्त्वा, तत्र गोकर्णेन उक्तम् आत्मदेवं प्रति। तर्हि आत्मदेवं प्रति नाम अस्मासु अपि आत्मा वर्तते इति कृत्वा वयं सर्वेपि आत्मदेवाः। एवं च अस्माकं पुरस्तात् कश्चिदेकः सद्ग्रन्थः भवति, कश्चिदेकः गुरुः भवति चेत् स एव गोकर्णः अस्ति। तर्हि गोकर्णेन तु स्वदायित्वं सम्यक्तया परिपाल्यते। आत्मदेवः स्वदायित्वं सम्यक् प्रकारेण न परिपालयति, अर्थात्
सर्वेपि आत्मदेवाः सन्ति, किन्तु पश्चात् तेन आत्मदेवेन यथा द्वौ श्लोकौ श्रुतौ एवं च पश्चात् जगतः सम्पर्कः सम्बन्धः तेन नष्टः कृतः, किन्तु तादृशम् अस्माकं न भवति, अस्माभिः तथा न समाचर्यते। अतः द्वितीयः दोषः अत्र दर्शितः वर्तते लोकवार्तायाः, अर्थात् लौकिकी चर्चा, यत्र परमार्थता नास्ति, आत्मविषयकं ज्ञानं नास्ति, आत्मविषयकं चिन्तनं नास्ति, आत्मतत्त्वस्य विषयः नास्ति, तादृश्यः वार्ताः लोकवार्ताः। यत्र जगतः एव चर्चा वर्तते, व्यवहारस्य चर्चा, न तु अध्यात्मतत्त्वस्य, न तु आत्मतत्त्वस्य, न तु रहस्यविद्यायाः, न तु सद्ग्रन्थानां, न तु कस्यचित् सद्गुरोः, न तु कस्यचित् समर्थपुरुषस्य, न तु मुक्तपुरुषस्य। तर्हि एवं प्रकारेण केवलं लोकवार्तया एव जीवनं याप्यते चेत् अपि अवसरः नास्ति। अन्यद् उक्तं विषयचिन्तनं, तृतीयः एकः दोषः दर्शितः वर्तते, विषयचिन्तनम्, अर्थात् आदिभौतिकजगतः विचारः, आदिभौतिकसुखस्य विचारः। मम पार्श्वे सम्पन्नता अस्ति, समृद्धिः अस्ति, वैभवः अस्ति, तुलनां करोति सः, तस्य पार्श्वे चतुश्चक्री वर्तते, मम पार्श्वे चतुश्चक्री नास्ति, तस्य पार्श्वे यन्त्रमस्ति, मम पार्श्वे नास्ति, तस्य शीतयन्त्रम् एवं प्रकारेण अस्ति, मम तादृशं नास्ति, तस्य गृहं वैभवपूर्णमस्ति, मम तादृशं नास्ति। तर्हि एवं प्रकारेण विषयस्य चिन्तनं करोति, तत्र च कालयापनं करोति चेदपि आत्मविस्मृतिः भवति। अत्र कारणानि प्रदत्तानि सन्ति। आत्मतत्त्वम् आत्मज्ञानं प्राप्तव्यमस्ति, तदर्थं बाधकतत्त्वानि कानि सन्ति। आत्मचिन्तनं कर्तुं मनुष्यः प्रवृत्तः किमर्थं न भवति? वयं जानीमः, अस्माकं सर्वेषामपि प्रथमं दायित्वं वर्तते यदस्माभिः आत्मज्ञानं प्राप्तव्यं वर्तते। यावत् आत्मज्ञानं न प्राप्नुमः तावत् कालपर्यन्तम् अस्माकं मुक्तिः नास्ति। अन्यत् सर्वं ज्ञातं, किन्तु स्वविषये यदि किमपि न ज्ञातम्, अन्ये कीदृशाः सन्ति तत्सर्वम् अस्माभिः ज्ञातं, किन्तु अस्माकं स्वस्वरूपानुसन्धानं न कृतम्, अर्थात् कोऽहम् इत्यस्य उत्तरं न प्राप्तं चेत् सर्वं व्यर्थमस्ति। तर्हि आत्मतत्त्वचिन्तने बाधकतत्त्वानि कानि? तर्हि तत्र प्रथमं बाधकतत्त्वं वर्तते निद्रा, द्वितीयं बाधकतत्त्वम् अस्ति लौकिकवार्ता, लौकिकजगतः चर्चा, तृतीयं बाधकतत्त्वम् अस्ति विषयचिन्तनं, शब्दादेः अर्थात् पञ्चविषयाणां चिन्तनम्, अर्थात् शब्द स्पर्श रूप रस गन्ध इति पञ्चविषयाः सन्ति। शब्दादेः इति उक्तं वर्तते, तर्हि एते पञ्चविषयाः सन्ति। एतेषां पञ्चविषयाणां चिन्तनेन आत्मचिन्तनं न भवति। एवं च विस्मृतेः, मनुष्यस्य स्वभावः सः विस्मरति। प्रातः जागरणं भवति, जागरणावसरे ज्ञानं भवति, विवेकचूडामणिं श्रुत्वा ओ मया तु एवं प्रकारेण ज्ञानपूर्णं जीवनं यापनीयमस्ति, मम जीवनस्य लक्ष्यं तु इदमेव भवतु, यथा भगवत्पादाः उपदिशन्ति तद्वद् मयापि एतद् नैरन्तर्येण इयं यात्रा साधनीया वर्तते इति भावः प्रातःकाले भवति। किन्तु यथा यथा दिवसस्य वृद्धिर्भवति तथा तथा वयं रजोगुणं प्रविशामः, एवं च विस्मरामः। पुनः रात्रौ निद्रा, पुनः प्रातः जागरणम्। अर्धघटिकात्मकः घटिकात्मकः कालः अस्माभिः चर्चया गच्छति, श्रवणेन गच्छति, वार्तया गच्छति। तर्हि अत्र उक्तं विस्मृतेः, विस्मरणं भवति। कस्य विस्मरणं भवति? जीवनलक्ष्यस्य। अस्माकं यत् जीवनलक्ष्यमस्ति, शास्त्रेषु यदुक्तं वर्तते, यत् तव मुख्यदायित्वं किं वर्तते, तव मुख्यं कार्यं किम् अस्ति, किमर्थं त्वं मनुष्यरूपेण विशिष्टः असि इति शास्त्रेषु यद् निगदितं वर्तते तद्वयं विस्मरामः। यावत् जीवेत् सुखं जीवेत्, ऋणं कृत्वा घृतं पिबेत्, भस्मीभूतस्य देहस्य पुनरागमनं कुतः। वार्तया कदाचित् वयम् आस्तिकाः इति वयं विचारयामः, किन्तु कदाचित् व्यवहारेण वयं चार्वाकाः, एवं प्रकारेण जीवनं यापयामः। तर्हि अत्र सङ्गतिः नास्ति।
कुत्र व्यवहारे। तर्हि अत्र विस्मृतेः भवतु भगवानेव कथयति यदि त्वं किमपि स्मरसि वा विस्मरसि तस्य कारणभूततत्त्वमपि अहमेव अस्मि। भगवद्गीतायां भगवता उक्तं वर्तते मत्तस्मृतिर्ज्ञानमपोहनं च मम कारणेनैव सर्वं तव स्मृतौ तव बुद्धौ सर्वं तिष्ठति मम कारणेनैव सर्वं विस्मरति त्वं विस्मरसि। तर्हि द्वयमपि परमात्मना एव भवति किन्तु स्वस्वरूपानुसन्धानं न भवति। तदर्थं विचाराः न क्रियन्ते न विचारयामः। इदमपि एकं कष्टं वर्तते मनुष्यरूपेण। अतः अत्र भगवत्पादे उक्तं क्वचित् अस्माभिः अवसरः न सम्प्राप्यते। अत्र उक्तं क्वचिन्नावसरं दत्त्वा आत्मतत्त्वचिन्तनाय आत्मतत्त्वस्य विचाराय अस्माभिः यदि अवसरः न प्रदत्तः स्वस्मै एव कालः न प्रदत्तः चेत् किं ततः किम् अन्येभ्यः अस्माभिः कालप्रदानं क्रियते। शास्त्रेषु उक्तं वर्तते दिवसे एकवारं स्वस्मै अपि कालः प्रदेयः। अहं मया सह अस्मि इति भावः। भगवद्गीतायां तु भगवता उक्तं किन्तु श्रीमद्भागवत महापुराणेपि भगवान् कथयति यदा देवर्षि नारदः भगवतः श्रीकृष्णस्य दिनचर्यां द्रष्टुं जीवनचर्यां द्रष्टुम् आगच्छति द्वारिकायां तस्मिन् समये तत्र भगवतः कीदृशी दिनचर्या आसीत् जीवनशैली आसीत् तत्र एकस्मिन् अध्याये भगवता वेदव्यासेन तद् निरूपितं वर्तते। तर्हि तत्र उक्तमस्ति यद् भगवान् प्रतिदिनं प्रातः उत्थाय आत्मचिन्तनं करोति। तर्हि स्वयं परमात्मा आत्मचिन्तनं करोति चेत् वयं तु जीवात्मानः अस्माभिस्तु कर्तव्यमेव भवति किन्तु महापुरुषाः स्वव्यवहारेण निजाचरणेन उपदिशन्ति। यद्यदाचरति श्रेष्ठ इति परमात्मना यदुक्तमस्ति तत् तथैव स्वयम् आचरणं कृत्वा अन्येभ्यः उपदिशति। तर्हि प्रातःकालः उत्तमः कालः वर्तते। शुद्धं वातावरणं भवति यस्मिन् समये अधिकः पुरुषार्थः न कर्तव्यः भवति एवं च मनः बहु शान्तं भवति इति कृत्वा स्थिरता झटिति आगच्छति। अतः अत्र उक्तम् आत्मना सह स्थातव्यम्। अतः यथा श्रीमद्भागवत महापुराणे तत्र द्वितीयस्कन्धे भगवतः अवताराणां विषये यदा यदा चर्चा आगच्छति तस्मिन् समये दत्तात्रेयावतारावसरे भगवान् कथयति यद् मया अहं दत्तः दत्तो मयाहमिति एवं प्रकारेण तत्र अस्ति। तर्हि मया अहं दत्तः तद्वदत्र अस्माभिः वक्तव्यमस्ति अहं मया सह अस्मि अहं मया सह तिष्ठामि मम सम्बन्धः मया सह मम उपवेशनं मया सह। अन्यैः सह उपविश्य अस्माभिः बहुधा चर्चा क्रियते किन्तु स्वेन सह कदा चर्चा भवति। तर्हि अत्र भगवत्पादैः इदं प्रोक्तं वर्तते यत् तदर्थम् अस्माभिः अवसरः न दीयते। अवसरः दातव्यः भवति। कीदृशः अवसरः अहं मया सह अस्मि तस्य अनुभूतिः। दिवसे एकघटिकात्मकः कालः न्यूनातिन्यूनः तत्र योजनीयः भवति। प्रातःकाले भवतु मध्याह्ने भवतु वा सायं भवतु किन्तु भवतु अवसरः देयः येन पुनः अस्माकं यत् लक्ष्यमस्ति यत् ध्येयवाक्यमस्ति वा अस्माभिः यत् साधनीयमस्ति तस्य पुनः पुनः मध्ये मध्ये अभ्यासः कर्तव्यः भवति स्मरणं कर्तव्यं भवति इति कृत्वा अस्माभिः स्वस्मै कालः देयः भवति। क्वचिन्नावसरं दत्त्वा चिन्तयात्मानमात्मनि एवं प्रकारेण अवसरः न दीयते। तेन कारणेन कदाचित् निद्रया कदाचित् लोकवार्तया कदाचित् विषयेषु आसक्तिः कदाचित् विस्मृतिः एतैर्दोषैः अस्माभिः विस्मर्यते। एवं च अन्ते पुनः भगवत्पादेन उक्तं कदाचित् अस्माभिः अवसरः न प्रदीयते। परमात्मना अवसरः प्रदत्तः अस्ति किन्तु सः अवसरः अस्माभिः न स्वीकृतः। भगवता भगवद्गीतायाः ज्ञानं दत्तं किन्तु अर्जुनेन न स्वीकृतं। तद्वत् परमात्मना तु 24 होरात्मकः घटिकात्मकः कालः सर्वेभ्यः समानतया प्रदत्तः किन्तु तस्य कालस्य येन प्रकारेण उपयोगः कर्तव्यः आसीत् तेन प्रकारेण अस्माभिः उपयोगः न कृतः। तेन कारणेन वयं खिन्नाः।
वयं दुःखिनः, वयं भ्रान्ताः। शास्त्राणां कार्यं वर्तते निर्भ्रान्ताः भवन्तु, भ्रान्तिरहिताः, मिथ्याज्ञानरहिताः, अध्यासरहिताः भवन्तु, अभ्याससहिताः भवन्तु। एवं प्रकारम् उक्तं। तर्हि मध्ये मध्ये अभ्यासः अपि आवश्यकः अध्यासनिवारणाय, एवं च स्वाध्यायः अपि आवश्यकः। तर्हि अभ्यासः भिन्नः, स्वाध्यायः भिन्नः। अभ्यासः सद्ग्रन्थानाम् अध्ययनं, किन्तु स्वाध्यायः इत्यस्य अर्थः भवति मध्ये मध्ये स्वस्यापि अध्ययनं भवति। पठितस्य पठनं तु स्वाध्यायः भवत्येव, किन्तु स्वस्य अभ्यासः। 24 होरात्मकः कालः ऋषिणा मुनिना अपि प्राप्यते, केनचित् उद्योगकार्येणापि प्राप्यते, कश्चित् व्यवसायं करोति सः अपि प्राप्नोति, कश्चित् बालकः क्रीडायामपि प्राप्नोति, एवं च सर्वेपि अर्थात् ब्रह्मचारिणः अपि तावानेव कालः, तेभ्यः अपि गृहस्थेभ्यः अपि तावानेव कालः, वानप्रस्थाश्रमे ये भवन्ति तेभ्यः अपि तावानेव कालः, ये सन्न्यस्ताश्रमे सन्ति तेभ्यः अपि समानः एव कालः वर्तते। किन्तु कः केन प्रकारेण समयस्य आयोजनं करोति तेनाधारेण निर्णयः भवति। तर्हि अत्र भगवत्पादैः एवं प्रकारेण निद्राया लोकवार्तायाः शब्दादेरपि विस्मृतेः क्वचिन्नावसरं दत्त्वा चिन्तयात्मानमात्मनि। त्वया आत्मना चिन्तनं कर्तव्यम् अस्ति। अर्थात् तव निग्रहः त्वयि भवतु, समयस्य आयोजनं त्वमेव कुरु। भवतु अन्यत् किमपि क्रियते, किन्तु आत्मचिन्तनं कर्तव्यम्। आत्मतत्त्वचिन्तने के विषयाः तादृशाः सन्ति ये बाधकाः सन्ति तदत्र भगवत्पादैः प्रतिपादिताः सन्ति। तर्हि अस्माभिः निर्णयः कर्तव्यः, यद् निद्रायां मम कियान् कालः गच्छति, लोकवार्तायां मम कियान् कालः गच्छति, शब्दादिविषयेषु मम कियान् कालः गच्छति, एवं च अहं कियत् कालपर्यन्तम् एतत् सर्वं विस्मरामि यद् मया आत्मचिन्तनं कर्तव्यम्। एवं च अन्तिमः उपायः परमात्मना भगवत्पादेन वा प्रदत्तः वर्तते, यत् परमात्मना तु अवसरः प्रदत्तः, किन्तु सः अवसरः मया स्वीकृतः वा न स्वीकृतः। तर्हि एवं प्रकारेण यदि मनुष्यः विचारं करोति, एवं च कालयापनं करोति चेत् सम्यक् प्रकारेण आत्मचिन्तनं कर्तुं शक्यते। तर्हि आदौ तु तद्विचारणीयमस्ति यत् कुत्र कुत्र मम कियान् कालः गच्छति। पश्चात् विचारः कर्तव्यः अस्ति यद् इदानीम् आत्मचिन्तने मया केन प्रकारेण कालयापनं कर्तुं शक्यते। विवेकचूडामणिग्रन्थाधारेण, भगवत्पादानां वचनाधारेण, एवं च आत्मचिन्तनेन मया यत् चिन्तनीयमस्ति तस्य चिन्तनस्य पुनः प्रारम्भः भवति। अस्तु, तर्हि कालः अत्र सञ्जातः। द्वाभ्यां श्लोकाभ्यां सत्रमिदम् अस्माभिः भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयादधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद्विश्वस्य मङ्गलं। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।